भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डम् पञ्चाधिकशततमः सर्गः। रामवाक्यम् ततः पुरुषसिंहानां वृतानां तैः सुहृद्गणैः शोचतामेव रजनी दुःखेन व्यत्यवर्तत। रजन्यां सुप्रभातायां भ्रातरस्ते सुहृद्वृताः मन्दाकिन्यां हुतं जव्यं कृत्वा राममुपागमन्। तूष्णीं ते समुपासीनाः न कच्चित् किञ्चिदब्रवीत्। भरतस्तु सुहृन्मध्ये रामं वचनमब्रवीत्। सान्त्विता मामिका माता दत्तं राज्यमिदं मम। दत्तदामि तवैवाहं भुङ्क्ष्य राज्यमकण्टकम्। महादेवाम्बुवेगेन भिन्नसे दुर्जलागमे दुरावारं त्वदन्येन राज्यखण्डमिदं महन्। गतिं कर इवाश्वस्य दाक्ष्यस्येव पतत्रिणः अनुगन्तुं न शक्तिर्मे गतिं तव महीपते। सुजीवं नित्यशस्तस्य यः परैरुपजीव्यते रामतेन तु दुर्जीवं यः परानुपजीवति। यथा तु रोपितो वृक्षः पुरुषेण विवर्तितः ह्रस्वकेन दुरारोहः रूढस्कन्धो महाद्रुमः। स यदा पुष्पितो भूत्वा फलानि न निदर्शयेत् सतां नानुभवेत् प्रीतिं यस्य हेतो प्ररोपितः। एषोपमा महाबाहो तमर्थं वेत्तुमर्हसि यदि त्वमस्मान् वृषभः भर्ता भृत्यान्न शादिः। श्रेणयस्त्वा महाराज पश्यन् वग्र्या च सर्वशः प्रतपन्तमिवादित्यं राज्ये स्थितमरिन्दमम्। तवानुयाने काकुस्थ मत्ता नर्दन्तु कुञ्जराः अन्तःपुरगदा नार्यः नन्दन्तु सुसमाहिताः। तस्य साद्विद्यमन्यन्त नागरा विविधा जनाः भरतस्य वशः श्रुत्वा रामं प्रत्यनुयाचतः। तमेवं दुःखितं प्रेक्ष्य विलपन्तं यशस्विनं रामः कृतात्मा भरतं समाश्वासयदात्मवान्। नात्मनः कामकारोऽस्ति पुरुषोऽयमनीश्वरः इदच्चेतरतश्चैनं कृतान्तपरिकर्षति। सर्वे क्षयान्तानि चयाः पतनान्ता समुच्चयाः संयोगा विप्रयोगान्ताः मरणान्तं च जीवितं। यथा फलानां पक्वानां नान्यत्र पतनात् भयम् एवं नरस्य जातस्य नान्यत्र मरणात् भयम्। यथा गारं दृढस्तूणं जीर्णं भूत्वा वसीदति तथा वसीदन्ति नराः जरामृत्युवशं गताः। अज्ञेति रजनी यातु सा न प्रतिनिवर्तते याद्येव यमुना पूर्णा समुद्रं लवणार्णवम्। अहोरात्राणि गच्छन्ति सर्वेषां प्राणिनामिह आयुंषि क्षपयन्त्याशु ग्रीष्मे जलमिवांशवः। आत्मानमनुशोचत्वं किमन्यमनुशोचसि आयुस्ते हीयते यस्य स्थितस्य च गदस्य च। सहैव मृत्युर्व्रजति सह मृत्युर्निषीदति गत्वा सुदीर्घमध्वानं सह मृत्युर्निवर्तते। गात्रेषु वलयप्राप्ताः श्वेताश्चैव शिरोरुहाः जरया पुरुषो जीर्णः किं हि कृत्वा प्रभावयन्। नन्तन्त्युदितादित्ये नन्तन्त्यस्तमिते रवम् आत्मनो नावबुध्यन्ते मनुष्या जीवितक्षयम्। हृष्यन् ऋतुमुखं दृष्ट्वा नवं नवमिहागतं ऋतूनां परिवर्तेन प्राणिनां प्राणसंक्षयः। यदा काष्ठं च समेयाता महार्णवे समेत्य च व्यपेयादां कालमासाद्य कञ्चन। एवं भार्या च पुत्रा च ज्ञातयश्च धनानि च समेत्य व्यवधावन्ति ध्रुवो ह्येषां विना भवः।
नात्र कच्चित् यथा भावं प्राणी समभिवर्तते तेन तस्मिन्न सामर्थ्यं प्रेतस्यास्त्यनुशोचतः यथा हि सार्थं गच्छन्तं ब्रूयात् कच्चित् पतिस्थितः अहमभ्यागमिष्यामि भ्रष्टतो भवतामिति एवं पूर्वैर्गतो मार्गः पितृपैतामहो ध्रुवः तमापन्न कथं शोचेत् यस्य न्यास्ति व्यतिक्रमः वयसः पतमानस्य स्रोतसो वा निवर्तिनः आत्मा सुखे नियोक्तव्यः सुखभाजप्रजा स्मृताः धर्मात्मा स शुभैः कृष्णः क्रतुभिश्चाप्तदक्षिणैः दूतपापो गतस्वर्गं पिता न पृथिवीपतिः भृत्यानाभरणात् सम्यक् प्रजानां परिपालनात् अर्थादानाच्च धर्मेण पिता न स्त्रिदिवं गतः कर्मभिस्तु शुभैरिष्टैः क्रतुभिश्चाप्तदक्षिणैः स्वर्गं दशरथः प्राप्तः पिता न पृथिवीपतिः इष्ट्वा बहुविधैर्यज्ञैः भोगान् चावाप्य पुष्कलान् उत्तमं चायुरासाद्य स्वर्गदः पृथिवीपतिः आयुरुत्तममासाद्य भोगानपि च राघवः स न चोष्य पिता ताद स्वर्गदः सत्कृतः सतां सजीर्णं मानुषं देहं परित्यज्य पिता हिनः दैवीमृद्धिमनुप्राप्तः ब्रह्मलोकविहारिणीं तं तु नैवं विदः कच्चिन् प्राज्ञः शोचितुमर्हति तद्विदो यद्विदच्चासि श्रुतवान् बुद्धिमत्तरः एते बहुविधा शोकाः विलापरुदिते तथा वर्जनीया हि धीरेण सर्वावस्थासु धीमता सस्वस्थो भवमाशोकः यात्वा चावसतां पुरीं तथा पित्रा नियुक्तोऽसि वशिना वददाम्बर यत्राहमपि तेनैव नियुक्तः पुण्यकर्मणा तत्रैवाहं करिष्यामि पितुरार्यस्य शासनं न मया शासनं तस्य त्यक्तुं न्यायमरिन्दम सत्वयापि सदा मान्यः स वै बन्धुसनः पिता तद्वच पितुरेवाहं सम्मतं धर्मचारिणां कर्मणा पालयिष्यामि वनवासेन राघव धार्मिकेनानुशंसेन नरेण गुरुवर्तिना भवितव्यं नरव्याघ्र परलोकं जिकीषताम् आत्मानमनुतिष्ठत्वं स्वभावेन नरर्षभ निशाम्यतु शुभं वृत्तं पितुर्दशरथस्य नः इत्येवमुक्त्वा वचनं महात्मा पितुर्निदेश प्रतिपालनार्थं यवीयसम्भ्रातरमर्तवच्च प्रभु मुहूर्ताद्विरराम रामः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे रामवाक्यं नाम पञ्चाधिकशततमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।